ओम श्रौत्रार्हन्ति जणैरुण्णैर्महर्षिभिरहृदिमन्तोष्टूयमानोऽप्यगुणो पूर्वार्धे कथितास्तुर्यं तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कर्मकर्तृत्वप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र वयम् आदौ ज्ञातवन्तः यत् कर्मकर्तृप्रयोगाः कथं भवन्ति, कर्मकर्ता नाम कः इति। तत्र मूले उक्तं यत् यदा सौकर्यातिशयं द्योतयितुं कर्तृव्यापारो न विवक्ष्यते तदा कारकान्तराण्यपि कर्तृसंज्ञान् लभन्ते स्वव्यापारे स्वतन्त्रत्वात् इति। तेन पूर्वं करणत्वादिसत्त्वे अपि सम्प्रति कर्तृत्वात् कर्तृलकारः भवति इति तत्र उक्तं। ततः च उदाहरणानि दृष्टानि। साध्वसिश्छिनत्ति, अत्र असिः करणभूतः कर्तृत्वं भजते सौकर्यातिशयद्योतनकारणात्। काष्ठानि पचन्ति, अत्रापि काष्ठानि करणभूतानि कर्तृत्वं भजन्ते सौकर्यातिशयद्योतनविवक्षाकारणात्। स्थाली पचति, अत्र स्थाली इति अधिकरणभूता कर्तृत्वं सम्पद्यते सौकर्यातिशयविवक्षाकारणात्। ततः कर्मणस्तु कर्तृविवक्षायां प्राक् सकर्मकाः अपि प्रायेण अकर्मकाः इत्युक्तं। कर्मकारके तु पूर्वं ये सकर्मकाः भवन्ति तेऽपि अकर्मकाः सम्पद्यन्ते। तत्र उक्तं तेभ्यः भावे कर्तरि च लकाराः भवन्ति इति। एवं खलु अकर्मकेभ्यः यथा पूर्वम् अस्माभिः भावे कर्तृजलकाराः भवन्ति इति पठितं खलु। तद्वत् प्रकृते कर्मकर्तृलकारे कर्मकर्तुः अपि भावे कर्तरि च लकाराः भवन्ति इति पठितं। करणकर्तुः अधिकरणकर्तुः वा तु तत्र नाम कर्तरिलकाराः उक्ताः एव। एवञ्च कर्मकर्तुः भावे उदाहरणद्वयमुक्तं। पच्यते ओदनेन भिद्यते काष्ठेन इति। ततः कर्तरी तु विशिष्टा व्यवस्था काचित् पठिता, तत्र कर्मवद्भावः भवति इति पठितं। नाम कर्तुः कर्मवत् भावः भवति इति। तत्र अपि च अयं कर्मवद्भावः न तु कर्मसंज्ञाविधानम् इत्यपि विशेषः अस्माभिः तत्र दृष्टः। सूत्रस्य अर्थः दृष्टः। कर्मस्थया क्रियया तुल्यक्रियः कर्ता कर्मवत् स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। ततः उक्तं कार्यातिदेशोऽयं, नाम अयं कार्यातिदेशः भवति। तेन यगात्मनेपदचिण्वदिटः स्युः कर्तुः अभिहितत्वात् प्रथमा, कर्तुः अभिहितत्वात् प्रकृते प्रथमैव भवति इत्युक्तम्। अतः पच्यते ओदनः भिद्यते काष्ठम् इति रूपद्वयं च अस्माभिः तत्र साधितं। लुङि अपि अपाचि अभेदि इति रूपाणि दृष्टानि। तत्र विशेषः व्याख्यायां प्रक्रियागतः विशेषः व्याख्यात्र स सूत्रः स्मारितः एव। ततः तत्र काञ्चन शङ्काम् उपस्थाप्य व्याख्यात्र तत्र परिहारः ग्रन्थकारेण परिहारोऽपि उक्तः। तत्र मूले उक्तं ननु भावे लकारे कर्तुः द्वितीया स्यात्।
कथम् अस्मात् अतिदेशात् कर्मवद्भावात् इति चेन्न, नाम तथा न भवति। कुतः? यतः लकारवाच्यः एव कर्ता कर्मवत् भवति। एवं खलु? नाम यत्र लकारः कर्तरी विहितः वर्तते तस्य एव तत्र कर्मवद्भावः भवति। यत्र तु लकारवाच्यः एव कर्ता नास्ति, एवं खलु? अर्थात् यत्र लकारः कर्तरि न विहितः वर्तते, भावे विहितः वर्तते, तत्र कर्मवद्भावः न भवति। तत्र युक्तिः आश्रिता का? लिङ्ग्याशिष्यङ् इति द्विलकारकाल लः इत्यनुवृत्तेः द्विलकारकात् लः इति तत्र तोर्लिः इत्यनेन लत्वं कृतं भवति। तत् गतपाठे अहं वक्तुं विस्मृतवान्, परन्तु तत् स्पष्टमेव इति कृत्वा नोक्तं। परन्तु सरलतार्थम् अधुना कथयन्नस्मि। द्विलकारकात् लः इत्यनुवर्तते, नाम प्रश्लेषः तत्र भवति। प्रश्लेषसामर्थ्यात् तत्र अयमर्थः लभ्यते यत् लकारवाच्यः यः कर्ता तत्र एव कर्मवद्भावः कर्मवत्कर्मणा तुल्यक्रियः इत्यनेन भवति इत्युक्तम्। भावे प्रत्यये च, नाम भावे यत्र प्रत्ययः कृतः भवति, लकारादिः प्रत्ययः यत्र कृतः भवति, तत्र तु कर्तुः लकारेण अनुपस्थितेः, नाम कर्तुः तत्र नाम लकारवाच्यः कर्ता तत्र न भवति इति तत्र सिद्धान्तितम्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कुत इत्यतः लकारवाच्य एव हि कर्ता कर्मवदिति। तच्च कुत इत्यतः लिङ्ग्याशिषीति व्यत्ययो बहुलं लिङ्ग्याशिष्यङ् इति संहितया पाठे लकारात् पूर्वं लकारान्तरं हलोयमाञ्यमिलोपः इति लुप्तं प्रश्लिष्यते। ततश्च ल इति द्विलकारात् सूत्रात् ल इति षष्ठ्यन्तं कर्मवत्कर्मणा इत्यत्र अनुवर्तते। तथा च लः कर्ता कर्मवत् इति लभ्यते, वाच्यत्वं षष्ठ्यर्थः। तथा च लकारवाच्यः कर्ता कर्मवत् इति पर्यवस्यति इत्यर्थः। अस्त्वेवं प्रकृते किमायातम् इत्यतः भावे प्रत्यये च कर्तुः लकारेण अनुपस्थितेः इति। तत्र भावस्य एव तद्वाच्यत्वात् इति भावः इति। एतावत् पर्यन्तं वयं व्याख्याभागं च पठितवन्तः। अयम् अस्माकं क्रमे। तत्र प्रथमः पाठः कर्मकर्तृतिङ्प्रकरणस्य प्रवृत्तः। अधुना तावत् तिङन्ते कर्मकर्तृतिङ्प्रकरणस्य अस्य द्वितीयः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रे उच्यते, व्याख्याता इङ्गितं करोति मूलं प्रति, अत एवेति इति। तत्र मूले या पङ्क्तिः उक्ता तां पङ्क्तिं वयं पठामः, ततः परं तस्याः समन्वयनं करिष्यामः। तत्र उच्यते, अतः एव कृत्यक्तखलर्थाः कर्मकर्तरि न भवन्ति इत्युक्तम्। तत्र उच्यते तयोरेव कृत्यक्तखलर्थाः, तयोरेव नाम भावकर्मणोरेव इत्युच्यते। तद् सूत्रमस्माभिः कृत्प्रकरणे तत्र विशेषेण कृत्यान् वयं पठिष्यामः, प्रत्ययान् तत्र विस्तरेण पठिष्यते। कथयति अत एवेति। व्याख्याता अग्रे कथयति लकारवाच्यस्य एव कर्मकर्तुः
कर्मवत्वविधानादेव कर्मवत्वविधानं नाम कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन तस्य च उदाहरणानि अपि बुद्धौ स्थापनीयानि, अन्यथा विषयः बुद्धेः इतस्ततः गच्छति। पच्यते ओदनः भिद्यते काष्ठं कथयति विधानादेव कृत्यक्तखलर्थाः प्रत्ययाः कर्मणि विहिताः इत्युच्यते। कर्मकर्तरि न भवन्ति। तस्य लकारवाच्यत्वाभावेन कर्मवत्वस्य तत्र अप्रवृत्तेरित्यर्थः। एवं खलु कृत्यक्तखलर्थाः प्रत्ययाः कर्मणि विहिताः। भावकर्मणोः इति अस्ति तत्र मम अत्र पुस्तके कर्मणि इति इकारः योजनीयः। यदि भवतामपि सः दोषः अस्ति तर्हि योजयन्तु अङ्कन्या। अस्तु, किं कथयति पुनः पठामि पङ्क्तिं। लकारवाच्यस्य एव कर्मकर्तुः कर्मवत्वविधानादेव कृत्यक्तखलर्थाः प्रत्ययाः कर्मणि विहिताः कर्मकर्तरि न विहिताः। नाम केवलं ते कर्मणि एव विहिताः वर्तन्ते, कर्मकर्तरि तु न विहिताः वर्तन्ते। भावे अपि सन्ति परन्तु तत्र कर्मणि सन्ति, कर्मकर्तरि न वर्तन्ते इति भावः। नाम यत् कर्म कर्ता जातः तस्मिन् अर्थे न विहिताः सन्ति। कुतः? तस्य कस्य कर्मकर्तुः। एवं खलु लकारवाच्यत्वाभावेन कर्मवत्वस्य तत्र अप्रवृत्तेरित्यर्थः। न तथा नास्ति। तस्य नाम लकारवाच्यस्य कर्मकर्तुः इति वा तथा तु वक्तुं न शक्यते। सत्यं कर्मकर्ता एव अत्र अस्ति, यतः गतपङ्क्त्या तथैव समन्वयनमस्ति खलु। यतः तत्र उक्तं कर्मणि विहिताः कर्मकर्तरि न भवन्ति इत्युक्तं। तस्य नाम कर्मकर्तुः लकारवाच्यत्वाभावेन कर्मवत्वस्य नाम कर्मवत्वं तत्र न भवति, तत्र अप्रवृत्तेरित्यर्थः इति। न तथापि न, वस्तुतः अत्र कर्म एव विहितं। तस्य इति शब्देन कर्मग्राह्यम् इति मम भाति। नाम ये कृत्यक्तखलर्थाः वर्तन्ते तेषु अर्थेषु तत्प्रत्ययानाम् अर्थे यत् कर्म वर्तते तस्य कर्मणः लकारवाच्यत्वं नास्ति। अतः कर्मवद्भावः तत्र न भवति इति पङ्क्तेः अभिप्रायः अत्र ग्राह्यः। एवं खलु। एतच्च भाष्ये स्पष्टम्। इदं विवरणं भाष्ये उक्तं वर्तते। एवं खलु। अस्य प्रयोजनं यद्यपि विस्तरेण तत्र कृदन्तप्रकरणे कदाचित् भवेत्, परन्तु अत्र आनुषङ्गिकतया नाम भावे लकारे कर्तुः द्वितीया स्यात् इति या आशङ्का कृता, तस्याः आशङ्कायाः परिहारः यः कृतः यत् भोः भावे लकारे कर्मवद्भावः एव न भवति। कुतः? लकारवाच्यः एव हि कर्ता कर्मवद् भवति इति उक्तं खलु। तत्रैव कर्मवद्भावः भवति। यत्र कर्ता लकारवाच्यः एव नास्ति, यत्र केवलं भावे लकारः विहितः वर्तते, तत्र कथं वा कर्मवद्भावः स्यात्? कर्मवद्भावः एव नास्ति तर्हि द्वितीयापि न भवति इति प्रतिपादयता तत्र उक्तम्। अतः एव नाम तत्र लकारवाच्यः एव कर्ता कर्मवद् भवति कृत्वा कृत्यक्तखलर्थाः कर्मकर्तरि न भवन्ति, किन्तु भावे एव भवन्ति, भावार्थे एव भवन्ति इति भावः। यतः अत्रापि कर्मवद्भावः नास्ति खलु इति कृत्वा। अग्रे व्याख्यात्रा कश्चन विचारः उच्यमानः वर्तते शेखरस्थः। तदनन्तरं
तत्र कृत्यक्तखलर्थेषु कृत्यान्तस्य भावे एकम् उदाहरणं प्रस्तौष्यति। अस्तु, अग्रे तर्हि यावत् शक्यं वयं पठामः। कथयति व्याख्याता, ननु सिनोतेर्ग्रासकर्मकर्तृकस्य इति एकं वार्तिकं वर्तते। इदं वार्तिकं ल्वादिभ्यश्च इति सूत्रपठनवेलायां पठ्यते। तत्र सिनोतेः षिञ्बन्धने इति स्वादिगणस्थः धातुः वर्तते। तस्य धातोः नाम कीदृशस्य ग्रासकर्मकर्तृकस्य निष्ठायाः तकारस्य नत्वं वक्तव्यम्। कथयति इति निष्ठा व्याख्याता कथयति इति निष्ठानत्ववार्तिके, नाम निष्ठा अर्थात् क्तप्रत्ययस्य तकारस्य नकारविधानपरके वार्तिके सीनः ग्रासः स्वयमेव इति तत्र उदाहरणं दत्तमस्ति। सीनः ग्रासः स्वयमेव इति भाष्ये कथम् उदाहृतम् एवं खलु, नाम तत्र क्तप्रत्ययः अस्ति खलु, सीनः इत्यत्र कृतप्रत्ययः वर्तते। षिञ् इति धातुः भवति, धात्वादेशस्सः इत्यनेन षकारस्य स्थाने सकारः, ततः क्तप्रत्ययः भवति। तस्य क्तप्रत्ययस्य कर्मकर्तृर्थे गम्यमाने प्रकृते सिनोतेर्ग्रासकर्मकर्तृकस्य इत्यनेन सूत्रेण नाम तकारस्य नकारः विधीयते। तदेव कथयन् अस्ति व्याख्याता अग्रे, क्तप्रत्ययस्य कर्मकर्तर्यभावात् इति चेदुच्यते। तर्हि अतएव भाष्यात् निष्ठा इति सूत्रविहितकर्मार्थकक्तप्रत्ययस्य एव कर्मकर्तरि अभावः इति विज्ञायते। सीनः ग्रासः स्वयमेव इत्यत्र तु गत्यर्थः कर्मकश्लिष अस्ति खलु सूत्रं, गत्यर्थः कर्मकश्लिषींस्थासवसजनरुहजीर्यदिभ्यश्च इत्यादिना कर्तरि विहितः क्तप्रत्ययः कर्मकर्तरि भवत्येव इति शब्देन्दुशेखरे विस्तरः। नाम कर्तरि क्तप्रत्ययः कर्मकर्तरि भवत्येव, परन्तु निष्ठा इत्यनेन विहितः क्तप्रत्ययः न भवति। गत्यर्थः कर्मक इत्यादिभिः विहितः क्तप्रत्ययस्तु भवत्येव इति शेखरग्रन्थे भाष्यस्य प्रामाण्यम् एव पुरस्कृत्य, भाष्यस्य एतत् प्रयोगज्ञापकमेव पुरस्कृत्य अयं सिद्धान्तः आविष्कृतः वर्तते इति भावः। सम्यक्, अस्तु, अयं विषयः प्रकृते मूले नास्ति। अयं नागेशद्वारा प्रतिपादितः अयं विषयः वर्तते। वयं तावत् अग्रे अग्रिमं विशेषम् अत्र पश्यामः। कथयति, भेतव्यं कुसुलेनेति, तदेव मूले उदाहरणं दत्तं, भेतव्यं कुसुलेन। कथयति, तत्र भेदधातोः तव्यत् इति प्रत्ययः वर्तते, भावे प्रयोगः अयम् उक्तं खलु। अतएव कृत्यक्तखलर्थाः कर्मकर्तरि न भवन्ति इत्युक्तं खलु। कुतः लकारवाच्यः एव हि कर्ता कर्मवत् भवति इति, एवं खलु। अग्रे कथयति, पुरुषप्रयत्नम् अनपेक्ष्य कुसूलकर्तृका भिधिक्रिया इत्यर्थः, एवं खलु। तत्र भेत्तव्यं कुसुलेन इत्यत्र क्षन्तव्यं कुसूलेन इति, नाम शस्त्रविशेषः। तर्हि पुरुषप्रयत्नम् अपि अनपेक्ष्य कुसूलकर्तृका भिधिक्रिया, नाम पुरुषस्य प्रयत्नः नापेक्षते, तत्र तावत् सौकर्यं वर्तते भेदनक्रियायाम् इति भावः। अतः भावे एव अयं प्रयोगः इत्युच्यते। सम्यक्, इति कश्चन विशेषः अत्र उक्तः। अवगतं खलु, यतोहि अत्र लकारवाच्यः कर्ता कुसूलः नास्ति, कृत्यवाच्यः वर्तते।
अतः अतः पूर्वं यः सिद्धान्तः ननु भावे कर्तुः द्वितीया स्यात् इत्यादिकं यदुक्तं तत्र यः विचारितः सिद्धान्तः सः सुष्ठुतया अत्र गृहीतः यदि तर्हि प्रकृते अपि पूर्णतया स्पष्टता जायते। अस्तु, व्याख्याते शङ्कते नन्विति मूले पश्यामः। ननु पचिभिद्योः कर्मस्था क्रिया विक्लित्तिः द्विभवनञ्च। नाम पचिः इत्यत्र भिदिः इत्यत्र च कर्मस्था या क्रिया वर्तते सा क्रिया क्रमशः विक्लित्तिः द्विधा भवनं च। नाम पचिः इत्यत्र कर्मस्था क्रिया विक्लित्तिः वर्तते, भिदिः इत्यत्र कर्मस्था क्रिया द्विधा भवनं वर्तते, द्वैधी भवनं वा वर्तते। एवं खलु। इदानीमिति मूले पश्यन्तु। सैवेदानीं कर्तृस्था न तु तत्तुल्या। इदानीमिति नाम कर्मणः कर्तृत्वविवक्षादशायाम् इति क्व पच्यते ओदनः भिद्यते काष्ठम् इत्यादिषु। एवं खलु। यतः तत्र एतद् वस्तुतः कर्मस्थया क्रियया तुल्यक्रियः इति यदुक्तं क्व कर्मवत् कर्मणा तुल्यक्रियः तद्दलकृत्यम् उच्यमानं वर्तते। कथयति सैवेदानीं कर्तृस्था न तु तत्तुल्या। कर्तृस्था अस्ति परन्तु इदानीं कर्मस्थया क्रियया अस्य कर्तृस्थक्रियायाः तुल्यत्वं वर्तते इति नास्ति इति आक्षिप्यमाणं वर्तते अथवा शङ्क्यमानं वर्तते। न तु तत्तुल्येति व्याख्याता कथयति। न तु तत्तुल्येति कथयति तुल्यत्वस्य भेदघटितत्वादिति भावः। तुल्यत्वं सादृश्यं, तुल्यत्वं नाम सादृश्यं, सादृश्यत्वं चेत् तर्हि कौचन द्वौ खलु अपेक्षितौ। अत्र तु यः कर्म यत् कर्म आसीत् स एव अधुना कर्ता अस्ति। तुल्यता कदा? यदि कर्म किञ्चन पृथक् भवेत्, कर्ता कश्चन पृथक् भवेत्, तदा खलु तुल्यता। भेदघटितत्वात् नाम भेदः अपेक्षितः। कर्म किञ्चन भिन्नमपेक्षितं, कर्ता कश्चन भिन्नः अपेक्षितः। एवं खलु। अर्धाङ्गीकारेण परिहरति सत्यं। पूर्णतया भवतः आक्षेपे अथवा भवतः उपस्थापिते अस्मिन् पक्षे अङ्गीकारः नास्ति, सत्यं। सत्यमिति कथयति। विक्लित्ति द्विधा भवनञ्च कर्मस्थमेव सम्प्रति कर्तृस्थमिति युक्तं, भवता सम्यक् उक्तं। परन्तु न तु तत्तुल्या इति यद्भवता उच्यमानं वर्तते तत् सम्यक् नोक्तम्। अतः कथयति व्याख्याता तथापि तयोः तुल्यत्वाभावस्तु न इत्यर्थः। तयोः तुल्यत्वं नास्ति इति तु नास्ति। एवं खलु। कुतः न इति चेत् कथयति कर्मत्वेति तत्र युक्त्या तत्र तुल्यत्वम् अस्ति इति प्रतिपाद्यमानं वर्तते। कर्मत्वेति मूले पङ्क्तिः पठनीया। कर्मत्वकर्तृत्व अवस्थाभेदोपाधिकं तत्समानाधिकरणक्रियायाः भेदमाश्रित्य व्यवहारः। एतद् व्याख्याता बोधयति। कर्मत्वकर्तृत्वे ये अवस्थे नाम यः इदानीं कर्मकर्तृत्वं प्राप्तवान् अस्ति, कर्ता यत् कर्मवद्भावं प्राप्तवान् अस्ति, कथयति तत्र कर्मत्वकर्तृत्वे ये अवस्थे नाम धर्मविशेषौ तयोः भेदः धर्मविशेषात्मकः यः भेदः नाम पूर्वं वस्तुतः मूलावस्थायां कर्म आसीत्, पुनः कर्मकर्तृत्वं प्राप्तं, कर्मकर्तुः तत्र कर्मवद्भावः जातः।
तत्रापि कर्मस्थया क्रियया तुल्यत्वं यदा जातं तदा एवं खलु कथयति तयोः भेदः स एव उपाधिः उपाधिः नाम निमित्तं नाम कर्मावस्था तदनन्तरं सौकर्यातिशयद्वारा कर्तृवस्था इति अवस्थाद्वयम् उभयोः भिन्नं भिन्नं वर्तते अस्ति तु एकमेव नाम तदेव कर्म कर्तृत्वं प्राप्तवत् वर्तते इति भावः कथयति उपाधिः अर्थात् निमित्तं यस्य तथाविधं कर्मत्वकर्तृत्वसमानाधिकरणक्रियाभेदमाश्रित्य अधिकरणं समानं वर्तते परन्तु उभयोः अवस्थागतभेदः वर्तते अधिकरणं नाम तदेव कर्म अधुना कर्ता वर्तते परन्तु कर्तृत्वं कर्मत्वं कर्तृत्वम् इति तु इत्याख्यः अवस्थाभेदः तु भिद्यते एव कथयति कर्मत्वकर्तृत्वसमानाधिकरणक्रियाभेदमाश्रित्य तुल्यत्वव्यवहारः इत्यर्थः अतः अत्र तुल्यत्वव्यवहारः उच्यते कथयति वास्तवभेदाभावेपि नाम वस्तुतः भेदः नास्ति तथापि औपाधिकभेदात् उपाधिः नाम निमित्तम् औपाधिकभेदात् कर्मस्थक्रियातुल्यक्रियत्वं कर्मकर्तुः इति भावः तादृशकर्मकर्ता च तादृशतुल्यत्वे लब्धे सति कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन तुल्यत्वं प्राप्नोति इति भावः सम्यक् इति कञ्चन पक्षम् उपस्थाप्य सैद्धान्तिकीं शङ्काम् उपस्थाप्य तस्याः समाधानम् अत्र ग्रन्थकारेण कृतम् समीचीनम् अधुना अग्रे गच्छामः किं कथयति कर्मणा इति किं कर्मवत् कर्मणा तुल्यक्रिया इत्युक्तं खलु तत्र च तस्मात् अर्थः कः लब्धः कर्मस्थया क्रियया तुल्यक्रियः कर्ता कर्मवत् स्यात् इति तर्हि कर्मणा इति यदि पदमेव न स्यात् तर्हि कर्मवत् तुल्यक्रियः इति सूत्रं स्यात् तर्हि कः अर्थः सूत्रस्य भवेत् क्रियातुल्यः क्रियातुल्यक्रियः कर्ता कर्मवत् स्यात् अथवा तुल्यक्रियः कर्मवत् स्यात् केन तुल्यक्रियः इति विशेषनिर्बन्धः न भविष्यति कर्मणा तुल्यक्रियो वा कर्त्रा तुल्यक्रियो वा करणेन तुल्यक्रियो वा अधिकरणेन अपादानेन सम्प्रदानेन वा तुल्यक्रियः वा इति अनिष्टार्थप्रतीतिः भविष्यति तदेव पृच्छति न सूत्रे कर्मणा इति कुतः उक्तं किमर्थम् उच्यते इति तस्य समाधानम् अग्रे कथयति अनिष्टत्वमपि प्रतिपादयिष्यति नाम प्रत्युदाहरणमपि अत्र प्रतिपादयिष्यते कथयति आम् व्याख्याता इङ्गितं करोति करणाधिकरणाभ्यामिति तदर्थं मूले द्रष्टुं शक्यते एवं खलु मूले पङ्क्तिः उक्ता करणाधिकरणाभ्यां तुल्यक्रिये पूर्वोक्ते साध्वसिरित्यादौ मा भूत् किं मा भूत् कर्मवद्भावः मा भवेत् कर्मवद्भावः यदि जातः तर्हि तदेव यगादीनि प्रवर्तेरन् तत्सर्वम् अग्रे कथयिष्यति व्याख्याता असिना छिनत्ति मूले उक्तं खलु करणाधिकरणाभ्यां तुल्यक्रिये पूर्वोक्ते साध्वसिरित्यादौ साध्वसिश्चिनत्ति खलु अपि च किमुदाहरणं तत्र दृष्टमन्यत् काष्ठानि पचन्ति इति सम्यक् पुनः व्याख्यातारं पश्यन्तु असिना छिनत्ति स्थाल्यां पचति इत्यत्र करणाधिकरणयोः यः व्यापारः स एव असिश्छिनत्ति स्थाली पचति इत्यत्र कर्तृस्थः एवं खलु इति तत्रापि कर्मत्वं स्यात्
तन्निवृत्त्यर्थं कर्मणा इति पदमित्यर्थः। कर्मोत्कर्मणातुल्यक्रियाः इत्यत्र तदर्थं तन्निवृत्त्यर्थं कर्मणा इति पदनिवेशः कर्तव्यः इत्यर्थः। एवं खलु कथयति ननु कर्मवत्कर्मणा नाम अस्मिन् पक्षे किञ्चित् अस्वारस्यम् अस्ति। नाम अत्र तु कर्मवद्भावनिवृत्तिः प्रकारान्तरेणापि सम्भवति इति कथयन् अस्ति। किं कथयति ननु कर्मवत्कर्मणातुल्यक्रियाः इत्यत्र धातोरेकाचः लादे क्रियास्मि विहारे यङ् इत्यतः धातोः इत्यनुवर्तते। धातोर्वाच्यया क्रियया तुल्यक्रियाः इत्यर्थः। करणत्वाद्यवस्थायां वस्तुतः सन्नपि असि स्थाल्योः व्यापारः न धातुपात्तः। सम्यक् धातुपात्तः एव नास्ति इति कृत्वा धातु इत्यस्य अनुवृत्त्या कर्मवत्कर्मणा तुल्यक्रियः इत्यनेन कर्मवद्भावः न भवति कथयति इति नोक्तदोषः। अतः यद्भवता उक्तं किमुक्तं करणाधिकरणाभ्यां तुल्यक्रिये पूर्वोक्ते साध्वसाधृत्यादौ मा भूत् तदर्थं कर्मणा इति पदमपेक्षितमिति नास्ति। यथा तत्र तु प्रकारान्तरेण धातोः इति पदनिवृत्त्या तत्र कर्मवद्भावस्य निवृत्तिः जायते। अतः अस्मिन् पक्षे अस्वारस्यं वर्तते ग्रन्थकारस्य। अतः प्रबलं कारणं तत्र कर्मणा इति पद इति दलनिवेशे अग्रे कथयन् अस्ति। किं कथयति इति अस्वरसादाः किम् आह किञ्चेति किञ्च मूले पश्यन्तु किञ्चेति गच्छति ग्रामे इति मूले पश्यन्तु किञ्च कर्तृस्थक्रियेभ्यो मा भूत् इत्युक्तं। तत्र उदाहरति किं गच्छति ग्रामः अत्र कर्तृस्था क्रिया वर्तते। ग्रामः अत्र कर्मकर्तृभूतः। एवं खलु व्याख्याता कथयति मार्गस्य अविषमनिष्कण्टकतया प्रत्यासन्नतया च श्रमं विना प्राप्त्याश्रयो भवति इत्यर्थः। कः प्राप्त्याश्रयः भवति? ग्रामः नाम मार्गः तथा निष्कण्टकः वर्तते, अविषमः वर्तते, प्रत्यासन्नः एव वर्तते, समीपे एव वर्तते, बहु तत्र गन्तुं क्लेशः नास्ति। अतः एतादृशकर्तृस्थक्रियेभ्यः तत्र कर्मकर्तुः कर्मवद्भावः मा भूत्। यथा अत्रापि कर्मवद्भावः यदि स्यात् तर्हि गम्यते ग्रामः इति अनिष्टप्रयोगः प्रकृतस्थले स्यात्। एवमेव आरोहति हस्तीति कथयति अंकुशाघातादि हस्तिपकव्यापारं विना स्वयमेव न्यग्भवन्न आरोहणाश्रयो भवति इत्यर्थः। कः? हस्ति इति भावः। अत्रापि कर्तृस्थक्रियात् तत्र हस्ति इत्येतस्य कर्मवद्भावः न स्यात्। कर्मवद्भावे सति अन्यथा आरुह्यते हस्ति इति किमपि अनिष्टं रूपं स्यात् इति भावः। एवं खलु इति कश्चन विशेषः अत्र उक्तः। अत्र तदेव पञ्चमी अवगता खलु कर्तृस्थक्रियेभ्यः धातुभ्यः इति भावः। कर्तृस्थक्रिया युक्ताः धातवः ये सन्ति तेभ्यः धातुभ्यः अथ तेषु धातुषु प्रयुक्तेषु कर्मकर्तुः पुनः कर्मवद्भावः न स्यात् इत्येतदर्थं सूत्रे कर्मणा इति पदस्य निवेशः कर्तव्यः इति भावः। एवं खलु इति
अस्त्यत्र कश्चन विशेषः। अत्र उदाहरणान्तरमपि प्रस्तौति, नाम कर्मणा इति पदस्य दलप्रयोजनपरतया प्रत्युदाहरणान्तरम् इतोपि उपस्थापयति। व्याख्यात इङ्गितं करोति। अधिगच्छति शास्त्रार्थः स्मरति श्रद्दधाति वेति, मूले उक्तं खलु। अधिगच्छति शास्त्रार्थः स्मरति श्रद्दधाति वा कथयति। पूर्वार्धमिदं नाम श्लोकस्य पूर्वार्धम् इदं वर्तते, उत्तरार्धम् इतोपि वर्तते। उत्तरार्धं व्याख्यातः कथयति यत्कृपालेशतस्तस्मै नमोऽस्तु गुरुवे सदा। अधिगच्छति, कथं समग्रः श्लोकः? अधिगच्छति शास्त्रार्थः स्मरति श्रद्दधाति वा यत्कृपालेशतस्तस्मै नमोऽस्तु गुरुवे सदा इत्युत्तरार्धं। तर्हि अत्रापि पश्यन्तु, अधिगच्छति शास्त्रार्थः एवं खलु। शास्त्रार्थः प्रकृते कर्मकर्तृभूतः वर्तते। तर्हि अपि च प्रकृते कर्तृस्थक्रियायुक्तः धातुः अधि उपसर्गपूर्वः गमधातुः एवं खलु। इणधातुः अस्ति प्रायः, तस्य गादेशः गम्मी इति आदेशः भवति वा इति, एवं खलु। अतः अन्यथा अत्रापि कर्मणा इति पदनिवेशाभावे अत्रापि कर्मवद्भावे सति यगादिः स्युः, तेन अधिगम्यते शास्त्रार्थः इति किमपि अनिष्टं रूपं स्यात् प्रकृतस्थले, कर्मकर्तृस्थले इति भावः। सम्यक् तद् व्याख्याता इतोपि अग्रे प्रतिपादयन्नस्ति, कथयति गुरुकृपालेशादेव श्रमं विना स्वयमेव शास्त्रार्थः अधिगच्छति निश्चयविषयो भवति, स्मृतिविषयो भवति, श्रद्धाविषयो भवति इत्यर्थः। कथयति अत्र कर्मकर्तुः ग्रामादेः क्व गच्छति ग्रामः आरोहति हस्ति इत्यतः नाम सर्वस्यापि एतावता उक्तस्य उदाहरणस्य विषये कथयन् अस्ति ग्रन्थकारः। कथयति कर्मकर्तुः ग्रामादेः कर्तृस्थक्रियात्वेन नाम कर्तृस्थक्रियात्वं वर्तते इति कृत्वा, ग्रामादेः कर्तृस्थक्रियात्वं वर्तते इति कृत्वा कर्मस्थक्रियात्वाभावात् न कर्मत्वम्। एतत् सर्वं कथं सम्पन्नं? कर्मवत्वं न कर्मवत्वम्। एतत् कथं सम्पन्नं? कर्मवत् कर्मणा तुल्यक्रियः इत्यत्र कर्मणा इति दलनिवेशद्वारा सम्पन्नम् इति भावः। अग्रे कथति अतो न कर्मकार्यं यगादि किन्तु कर्तृकार्यं शबाद्येवेति भावः। सम्यक्। अतः सूत्रे कर्मणा इति दलनिवेशः नितराम् अपेक्षितः। अग्रे कथयति ननु, अग्रिमा या पङ्क्तिः अस्ति मूले तस्याः पङ्क्तेः विषये उच्यते। ननु कर्मकर्तुः ग्रामादेः, एषु एव उदाहरणेषु क्व गच्छति ग्रामः, आरोहति अस्ति, अधिगच्छति शास्त्रार्थः। ननु कर्मकर्तुः ग्रामादेः प्राप्त्याद्याश्रयत्वेन, एवं खलु, कर्मस्थक्रियत्वम् अस्त्येव इत्यतः। नाम कर्मस्थक्रियत्वम् अस्त्येव खलु तत्र। कर्मस्थक्रिया अस्ति चेत् कर्मस्थक्रिया तुल्यत्वं भवति, कर्मस्थक्रिया तुल्यत्वं भवति चेत् कर्मवद्भावः भवेत्। कर्मवद्भावः यदि भवति तर्हि प्रकृते यगादीनि अपि सम्पद्येरन् गम्यते ग्रामः इत्यादीनि अनिष्टानि रूपाणि स्युः। अतः अस्याः समस्यायाः अस्य आक्षेपस्य इदानीं समाधानम् अग्रे करिष्यते। इत्यतः आह यत्रेति
मूले पश्यन्तु, पङ्क्तिं पठन्तु। यत्र कर्मणि क्रिया कृतः विशेषः दृश्यते, व्याख्याता कथयति, यत्र क्रियाकृतः विशेषः वैलक्षण्यं दृश्यते, प्रत्यक्षम् उपलभ्यते, तत्र कर्मणि विद्यमाना क्रिया कर्मस्थक्रिया इत्युच्यते इत्यन्वयः। एवं खलु, नाम वैलक्षण्यं दृश्येत, तद् उदाहृत्य न वैलक्षण्यम् उदाहृत्य दर्शयति, येन व्याख्यातॄणां सौकर्यं स्यात्, क्षन्तव्य अध्येतॄणां सौकर्यं स्यात्। कथयति, तदुदाहृत्य दर्शयति, यथा यथा पक्वेषु तण्डुलेषु इति मूले पश्यन्तु। यथा पक्वेषु तण्डुलेषु, यथा वा छिन्नेषु काष्ठेषु। व्याख्यातादौ यथा पक्वेषु तण्डुलेषु इति एतस्य स्पष्टतां करोति। कथयति, तण्डुलावस्थापेक्षया विक्लित्तीकृतः विशेषः दृश्यते इति विशेषः। तण्डुलावस्थापेक्षया विक्लित्तीकृतः विशेषः दृश्यते। पूर्वं तण्डुलः आसीत्, इदानीं ते विक्लित्य पक्वाः जाताः वर्तन्ते इति विशेषः दृश्यमानः वर्तते। कथयति, अन्यत्रापि क्रियाकृतं वैलक्षण्यम् उदाहृत्य दर्शयति, यथा छिन्नेषु काष्ठेषु इति मूले उक्तं खलु। छिन्नेषु काष्ठेषु कथयति, अच्छिन्नापेक्षया वैलक्षण्यं दृश्यते विशेषः। एवं खलु। कथयति, गच्छति ग्राम इत्यादौ तु नैवमित्यत आह, न हीति मूले पश्यन्तु। न हि पक्वापक्वतण्डुलेष्विव गतागतग्रामेषु वैलक्षण्यम् उपलभ्यते। ग्रामेषु इति व्याख्याता कथयति, उपलक्षणमिदं पक्वापक्वतण्डुलेषु यथा क्रियाकृतं वैलक्षण्यम् उपलभ्यते, तथा गतागतग्रामे आरूढानारूढः हस्तिनि, आरोहति हस्ति इत्यत्र, एतदर्थमुच्यते इदम्। अधिगतानधिगते स्मृता स्मृते श्रद्धिता श्रद्धिते च शास्त्रार्थे, एतद् अधिगच्छति शास्त्रार्थे स्मरति श्रद्धाति वा इत्यत्र, एतदर्थमुच्यते। शास्त्रार्थे वैलक्षण्यं न दृश्यते इत्यर्थः। सम्यक्, क्रियागतं वैलक्षण्यम् अत्र न दृश्यते खलु। यथा पक्वम् अपक्वं, छिन्नम् अछिन्नं, तदा ग्रामं गतः अगतः, क्रियागतवैलक्षण्यं, तत्र क्रिया दर्शनमेव न भवति वस्तुतः। दर्शनं भवति चेदपि वैलक्षण्यं न दृश्यते। आरोहणम् अवरोहणम्, एवमेव शास्त्रस्य अवगमनम् अनवगमनं वा। कथयति, ग्रामगमनादौ कर्तरि एव श्रमादिवैलक्षण्यदर्शनात्, तत्र कर्तरि एव वैलक्षण्यं दृश्यते, कर्मणि तु न दृश्यते खलु। यथा तण्डुलभूतेषु अथवा छिन्नेषु काष्ठेषु दृश्यते, एवं खलु। अतः गच्छति ग्रामः इत्यादिषु तत्र कर्मस्थक्रिया न शङ्कनीया इति भावः। कर्मस्थक्रियातुल्यत्वं नास्ति इति कृत्वा कर्मकर्तुः कर्मवद्भावोऽपि नात्र भवति इति च विशेषः। सम्यक्। अग्रे कथयति, ननु ज्ञानेच्छयोः इव, व्याख्यातः अग्रिमम् अग्रे मूले यः विशेषः उच्यमानः वर्तते तद्बोधयितुकामः पक्षान्तरम् उपस्थापयन् अस्ति। कथयति, ननु ज्ञानेच्छयोः इव यत्नस्यापि कर्तृस्थत्वात्, यत्नविशेषः यद्वा कर्तृस्थत्वात् तद्वाचिनः क्रियोऽपि कर्ता न कर्मवत् स्यात् वा न वा। तेन किं ततश्च क्रियते घटः स्वयमेव इति यगादिः न सिद्ध्येत् इत्याशङ्क्य क्रियो न यत्नार्थत्वम् इत्याह। एवं खलु। किमाह, करोतिरुपादानार्थ इति मूले पश्यन्तु। करोतिरुपादानार्थः उत्पत्तिश्च कर्मस्थः, तदपि वक्ष्यते। कथयति, उत्पत्त्यनुकूलव्यापारार्थक इत्यर्थः।
एतच्च भूवादिसूत्रे भाष्ये स्पष्टं करोतेः उपादानार्थकत्वे तु कर्मस्थक्रियत्वं तत्कर्तुः उपपादयति उत्पत्तिश्च कर्मस्थेति मूले कथ्यते उत्पत्तिश्च कर्मस्था अग्रे कथ्यते उत्पन्ने अनुत्पन्ने च वैलक्षण्यस्य प्रत्यक्षत्वादिति भावः अत्र वैलक्षण्यम् अस्ति एव भोः इति तेनेति कथ्यते तेन करिष्यते घटः कथ्यते तेन क्रियः कर्तुः कर्मस्थक्रियत्वेन इत्यर्थः तथा च क्रियते घटः स्वयमेव इत्यत्र यक् भवत्येव अतः क्रियते घटः इति सिद्ध्यति एवं खलु तदेव च कथयति मूले यत्नार्थे तु नैतत् सिद्ध्येत् नाम यत्नार्थः यदि स्वीक्रियेत तर्हि तु इदं न स्यात् इदं न सिद्ध्येत् इति परन्तु ततः पूर्वं व्याख्याता करिष्यते इत्यपि दर्शयन् अस्ति मूले उक्तं खलु तेन करिष्यते घट इत्यत्र एव कथयन् अस्ति व्याख्याता तत्र तासि अपि विचारं कुर्वन् अस्ति यगादिषु तत्र तास् अपि अन्तर्भवति खलु अतः तत् कथयति नाम चिण्वद्भावादिषु तासः अपि प्रसङ्गो भवति खलु अतः कथयति तासि तु चिण्वदिट् पक्षे कारिता तदभावे तु कर्ता इति सिद्धवत्कृत्याः करिष्यते घट इत्यादि इति चिण्वदिट् पक्षे कारिष्यते इति रूपं तत्सर्वं पूर्वं कथं भवति पठितमस्ति अस्माभिः तदभावे तु ऋद्धनोः स्य इति इट् करिष्यते इति सीयुटश्चिण्वदिटि कारिशीष्ट इति आशीर्लिङ्गि तदभावे तु कृषीष्ट आशीर्लिङ्गि एव चिण्वदिडुभावपक्षे लुङि अकारी अकृत चिण्वद्भावपक्षे अकारी तदभावे अकृत सम्यक् अतः करोतेः अर्थे अस्माभिः तत्र कर्मवद्भावः न भवति इति न शङ्कनीयम् इति भावः तत्र भवत्येव इति भावः तेन यगादयः अपि भवन्त्येव इति भावः सम्यक् अग्रे कथयति नैतदिति मूले उक्तं खलु यत्नार्थत्वे तु नैतत् सिद्ध्येत् एवं खलु किं कथयति कर्मवत्त्वं न सिद्ध्येत् इत्यर्थः कथयति यतते इतिवत् तत्र इति एतदनन्तरं संहितां वारयन्तु तद् एकमेव पदमस्ति वत् इति योजने यतते इतिवत् सकर्मकत्वमेव न स्यात् इत्यपि बोध्यम् एतेनेति मूले तम् अग्रे भिन्नः विचारः मूले उक्तं खलु मूले गतपङ्क्तिः कथं यत्नार्थत्वे तु नैतत् सिद्ध्येत् ज्ञानेच्छादिवत् यत्नस्य कर्तृस्थत्वात् ज्ञानेच्छादिवत् नाम तदेव अधिगच्छति शास्त्रार्थः स्मरति श्रद्धधाति वा अथवा ग्रामं गच्छति ग्रामः आरोहति हस्ति इत्यादिवत् इति भावः सम्यक् एतेनेति नाम ज्ञानस्य कर्तृस्थव्युत्पादनेन तत्र इदानीम् अग्रे भाष्यप्रयोगसङ्गतिः प्रतिपाद्यमाना वर्तते ज्ञानेच्छादिवत् यत्नस्य कर्तृस्थत्वात् इति पूर्वमुक्तं खलु अधिगच्छति शास्त्रार्थः कथयति व्याख्याता कथयति एतेन ज्ञानस्य कर्तृस्थव्युत्पादनेन इति कथयति अनुव्यवस्यमाने अर्थे इति व्याख्यातं भाष्ये प्रयोगः कृतः वर्तते कः अनुव्यवस्यमाने वस्यमाने अर्थे इति व्याख्यातं व्याख्याता कथयति अर्धे अनुव्यवस्यमाने अर्थे स्वयमेव निश्चयविषयतां सम्पद्यमाने इति उदाहरणस्य अर्थः भाष्ये अयं प्रयोगः कृतः वर्तते कः अनुव्यवस्यमाने इति कथयति व्याख्यातम् इति कथयति समर्थितमित्यर्थः नाम भाष्यप्रयोगः अत्र समर्थितो भवति इति भावः कथयति कथं समर्थितमित्यतः कर्तृस्थत्वेन यागभावादिति यथा तत्र
कर्तृस्थक्रियेभ्यः कर्मोद्भावः न भवति इति कृत्वा गच्छति ग्रामः आरोहति हस्ति अधिगच्छति शास्त्रार्थः तद्वत् अनुव्यवस्यमाने अर्थे इत्यपि प्रयोगः भाष्यस्य सिद्ध्यति भावः कुतः कर्तृस्थत्वेन यगभावादिति मूले पश्यन्तु कर्तृस्थत्वेन यगभावात् शनीकृते इति सर्वमग्रे वक्ष्यते शनि तत्र एकारः एकारमात्रा पूर्वमागतः वर्तते पूर्वं प्राक्तनमात्रं कर्तव्यम् अस्तु कथयति शनीकृते अस्तु शनिकृते पश्चात् आदौ व्याख्याता कथयति कर्तृस्थत्वेन यगभावादिति कथयति अनुव्यवसायोः निश्चयः नाम अनुव्यवसायः कः भवति निश्चयः अनुव्यवसायः निश्चयः कथयति तत्र कर्मकर्ता अर्थः सः न कर्मस्थक्रियः अर्थे अनुव्यवसायकृतवैलक्षण्याभावात् वैलक्षण्यं नास्ति इति कृत्वा किन्तु कर्तृस्थक्रिया एव अनुव्यवसायकर्तरि देवदत्ते हर्षादिदर्शनात् ततश्च कर्मवत्वाभावान् नयक् नाम कर्मवद्भावः कर्मवत् कर्मणा तुल्यक्रिया इत्यनेन कर्मवद्भावः न भवति इति कृत्वा यगपि नात्र भवति इति भावः कथयति यकि तु नाम यक् यदि स्यात् तर्हि तु कित्वात् घुमास्तागापाजाहारिसामहरीति ईत्वे अनुव्यवसीयमान इति स्यादित्यर्थः सम्यक् अग्रे कथयति ननु यगभावे कथं यकारश्रवणमित्यतः आह शनिति इदानीम् अस्य प्रयोगस्य पूर्णतया सिद्धिं दर्शयति श्यनिति कथयति शो अन्तःकर्मणि इति धातोः अनुपूर्वात् उपसर्गवशेन निश्चयवृत्तेः आने आने अर्थात् चानशः आन एषः वक्ष्यते अस्मिन् विषये अपि आने कृते शनि ओतश्यनि इत्योकारलोपे अनुव्यवस्यमान इति रूपसिद्धेः इत्यर्थः इदानीं पुनः अत्र पूर्वपक्षः कः ननु कर्मवत्वाभावे भावकर्मणोः इति आत्मनेपदाभावात् कथमिह लटः शानच् एवं खलु कथयति तस्य आत्मनेपदत्वादित्यतः आह ताच्छील्यादौ इति मूले पश्यन्तु ताच्छील्यादौ अयं चानश् शानच् नास्ति भोः अत्र तु चानश् अस्ति कथयति ताच्छील्यवयोवचनशक्तिषु चानश् इत्यनेन चानश् इत्यर्थः तस्य च लादेशत्वाभावेन आत्मनेपदत्वाभावात् नाम सः तु लादेशः शानचः वत् लटश्चतुर्शानचावत् प्रथमसामानाधिकरण इत्यनेन लादेशत्वं तु तस्य नास्ति खलु आत्मनेपदत्वाभावात् कर्मवत्वाभावेपि कर्मकर्तरि प्रवृत्तिर्निर्बाधः तस्य कर्मकर्तरि तु प्रवृत्तिः भवत्येव कर्मवत्वं नास्ति चेदपि तदाह नत्वात्मनेपदमिति नत्वात्मनेपदम् आत्मनेपदमत्र नास्ति एवं खलु इति कश्चन विशेषः उक्तः भाष्यस्य च प्रयोगस्य अतीव उत्कृष्ट्या प्रमाणसंवलितया युक्त्या सिद्धिः प्रदर्शिता सम्यक् ततः अधुना अग्रे उच्यते ननु अन्योन्यं स्पृशतः अग्रे अग्रे वार्तिकमारब्धमेव वर्तते तस्य वार्तिकस्य अवतरणिकां निबध्नाति व्याख्याता कथयति ननु अन्योन्यं स्पृशतः स्वयमेव यज्ञदत्तदेवदत्तौ इति कश्चन प्रयोगः अन्योन्यं स्पृशतः स्वयमेव यज्ञदत्तदेवदत्तौ इत्यत्र कर्मवत्वात् यगादि स्यात् तर्हि अन्योन्यं स्पृश्येते स्वयमेव यज्ञदत्तदेवदत्तौ इति अनिष्टं रूपं स्यात् एवं खलु रूपं तु किमपेक्षितम् अन्योन्यं स्पृशतः स्वयमेव यज्ञदत्तदेवदत्तौ इत्येव परन्तु प्रकृते कर्मवत्वं तु भवत्येव एवं खलु
अत्र यज्ञदत्तदेवदत्तौ कर्मकर्तृभूतौ तयोः कर्मवद्भावः यदि जातः तर्हि यगादयः स्युः, स्पृशतः इति प्रयोगः न स्यात्, यगादिरहितः प्रयोगः न स्यात्। एवं खलु कथयति। तत्र हि स्पृशिः, तत्र अनुस्वारः मम पुस्तके जातः वर्तते, पृ एतस्य उपरि सः अपसारणीयः। तत्र हि स्पृशिः संयोगानुकूलव्यापारार्थकः, उभावपि कर्तारौ कर्मभूतौ च। एवं खलु, कर्मकर्तारौ कर्मभूतौ वर्तेते, कर्तारौ अर्थात् कर्मकर्तारौ इति भावः। कथयति स्पर्शनक्रियायाः एकत्वे अपि आश्रयभेदात् तद्भेदमाश्रित्य यज्ञदत्तनिष्ठां स्पर्शनक्रियां प्रति देवदत्तस्य कर्मत्वम्। एवं देवदत्तनिष्ठां स्पर्शनक्रियां प्रति यज्ञदत्तस्य कर्मत्वम्, उभयोः मितः कर्मत्वम् अस्ति। एवं कर्तृत्वम् अपि उभयोः ज्ञेयं, कर्तृत्वमपि उभयोः वर्तते एव। एवं खलु। एवञ्च उभयोः कर्तृत्वकर्मत्वसत्त्वात् एकस्मिन् कर्तरि कर्मणि वा या स्पृशिक्रिया सा एव इतरस्मिन् कर्तरि कर्मणि वा वर्तते इति कर्मवत्त्वं स्यात्। कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन कर्मवद्भावः स्यात्। कर्मवद्भावः स्यात् तर्हि यगादयः स्युः। कथयति आश्रयनिबन्धनं भेदमाश्रित्य तुल्यक्रियत्वोपपत्तेः, नाम तुल्यक्रियोपपत्तिरपि अत्र अस्ति एव। अतः कर्मवत् कर्मणा तुल्यक्रियः इत्येतस्य यावान् सूत्रार्थः वर्तते सः सर्वोऽपि अत्र उपतिष्ठत एव खलु। एवं खलु। ततः कथयति स्पृष्टास्पृष्टयोः अन्योन्यसंयोगकृतहर्षादितदभावदर्शनाच्च इत्यतः आह। नाम अतः प्रकृते नाम कर्मवद्भावः प्राप्तः, नाम कर्मवत् कर्मणा तुल्यक्रियः इत्येतस्य सूत्रस्य सर्वाण्यपि निमित्तानि अत्र वर्तन्ते। तानि निमित्तानि सन्ति इति कृत्वा कर्मवद्भावः स्यात्, कर्मवद्भावः यदि स्यात् तर्हि यगादयः स्युः, अनिष्टं रूपं स्यात्, स्पृशतः इति रूपं न स्यात्। तदर्थं किं कर्तव्यं, तदर्थं प्रकृते निषेधः आरब्धव्यः। निषेधः अत्र उच्यमानः वर्तते वार्तिकेन, वार्तिकञ्च वर्तते एवं। कथं सकर्मकाणां प्रतिषेध इति मूले वार्तिकं दृश्यते खलु। सकर्मकाणां प्रतिषेधो वक्तव्यः, अर्थः सामान्येन ज्ञायते एव खलु। नाम सकर्मकाः सन्ति ये धातवः, तेषु कर्मवद्भावस्य निषेधः वक्तव्यः इति भावः। व्याख्याता कथयति एककर्मकाणां छिदिभिदिप्रभृतीनां कर्मणः कर्तृत्वविवक्षया अकर्मकाणां कर्तुः कर्मवत्वम् उक्तम्। एवं खलु। ये तु द्विकर्मकाः कर्मणः कर्तृत्वविवक्षायामपि सकर्मकाः धातवः, तेषां धातूनां कर्मकर्तुः कर्मवत्वप्रतिषेधो वक्तव्यः इत्यर्थः इत्युच्यते। एवं खलु। इति विशेषेण वार्तिकार्थः अत्र फलति। उदाहरणे इतोपि स्पष्टीभविष्यत्येव। यः पूर्वपक्षः एतावता आरब्धः वर्तते स चापि अत्र बुद्धौ अस्माभिः स्थापनीयः एव। सम्यक् कथयति अन्योन्यं स्पृशत इति। कथयति कर्मवत्वे तु यकी तङि च स्पृश्येते इति स्यादिति भावः खलु। कथयति सकर्मकाणां प्रतिषेधः इत्यस्य उदाहरणान्तरमाह अजाग्रामन्नयतीति। कथयति अजाग्रामं स्वयमेव प्राप्नोति इत्यर्थः। एवं खलु। कथयति अत्र नयनं प्रति अजायाः कर्मणः कर्तृत्वविवक्षायामपि ग्रामम् आदाय सकर्मकत्वान् न कर्मवत्वम् इति भावः। सम्यक्। अग्रे कथयति
अग्रे अत्र सन्ति विचाराः। एतान् विचारान् स्मरन्तः वयं पुनः अग्रे गमिष्यामः। वस्तुतस्तु गते अगते इति व्याख्यायाम् इतः अग्रे पठिष्यामः। मूले चापि अग्रिमं वार्तिकम् अस्माभिः पठिष्यते। एतद्वार्तिकस्थविचारान् समाप्य अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कर्मकर्तृ प्रकरणस्यास्य अस्माकं क्रमे द्वितीय एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।